ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే నమః వరవరద సర్వజనం మే వశమానయ స్వాహ. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః శివశక్త్యైకరూపిణ్యే ఓం నమః శివాయ. ఓం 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 శ్రీ గురుభ్యో నమః. ముగిలిచల్ల వేణుగోపాల దత్తాత్రేయ నమః. ఓం శ్రీకృష్ణాయ నమః. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీకృష్ణ శరణాష్టకం 1-2. सर्वसाधीनहीनस्य पराधीनस्य सर्वतः पापपीनस्य दीनस्य श्रीकृष्णशरणं मम. सर्वसाधनहीनस्य पराधीनस्य सर्वतः पापपीनस्य दीनस्य श्रीकृष्णशरणं मम. संसार सुख संप्राप्ति सन्मुखस्य विशेषतः बहिर्मुखस्य सततं श्रीकृष्णशरणं मम. सदा विषयकामस्य देहारामस्य सर्वदा दुष्टस्वभाववामस्य श्रीकृष्णशरणं मम. संसार सर्पदष्टस्य धर्मभ्रष्टस्य धर्मते लौकिकप्राप्तिकष्टस्य श्रीकृष्णशरणं मम. विस्मृतस्वीयधर्मस्य कर्ममोहितचेतसः स्वरूपज्ञानशून्यस्य श्रीकृष्णशरणं मम. संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनसः श्रीकृष्णशरणं मम. विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकरणासक्तेः श्रीकृष्णशरणं मम. विषयाक्रान्तदेहस्य वैमुख्यहृतसन्मते इन्द्रिया स्वगृहीतस्य श्रीकृष्णशरणं मम. एतदष्टकपाठेन एतदुक्तार्थभावनात् निजाचार्यपदाम्भोज सेवको दैन्यमाप्नुयात् इति श्रीहरिरायाचार्यविरचितं श्रीकृष्णशरणाष्टकं सम्पूर्णम्. ओम श्रीकृष्णाय नमः. ओम श्री वासुदेवाय नमः. ओम श्रीकृष्णाय नमः. ओम श्री वासुदेवाय नमः. श्रीकृष्ण शरणाष्टकं 2. स्वामिनी चिन्तया चित्तखेदखिन्न मुखाम्बुजः निमीलनेत्रयुगलः श्रीकृष्णशरणं मम. स्वामिनी चिन्तया चित्तखेदखिन्नमुखाम्बुजः निमीलनेत्रयुगलः श्रीकृष्णशरणं मम. मनोजभावभरितो भावयन्मनसारथिं मीलनव्याकुलमनाः श्रीकृष्णशरणं मम. निश्वास शुष्य वदनो मधुराधर पल्लवः मुरलीनादनिरतः श्रीकृष्णशरणं मम. निकुञ्जमन्दिरान्तस्था सुमपल्लवतल्पकृत् प्रतीक्षमाण स्वप्राप्तिं श्रीकृष्णशरणं मम. वियोगभावविहस द्वदनाम्बुजसुन्दरः आकर्णयन्नलिरुतं श्रीकृष्णशरणं मम. मुञ्चन्नश्रूडिविलुठन् गायन्मत्त इव क्वचित् नृत्यं रसासक्तमनाः श्रीकृष्णशरणं मम. शयान एकतस्तल्पे स्वप्नसम्बन्धसिद्धये प्रबोधपश्चात्तप्तो यः श्रीकृष्णशरणं मम.
रसात्मरसरीतिज्ञो रसलीलापरायणः रसात्मगोपी रसिकः श्रीकृष्णशरणं मम इति श्रीहतिरायाचार्य विरचितं श्रीकृष्णशरणाष्टकं सम्पूर्णम्। लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति।